அப்பா அம்மாவுக்கு நல்ல ரிட்டையர்மெண்ட் கம்யூனிட்டி தேடிட்டு இருந்தோம். அப்பதான் ஸ்ரீவத்சம் ஃபேஸ் 2 கௌஸ்துபம் ரிட்டையர்மெண்ட் கம்யூனிட்டி பத்தி தெரிஞ்சிட்டோம். சீனியர் சிட்டிசன்ஸ்க்காக நம்ம கௌஸ்துபம்ல ஆம்புலன்ஸ் ஃபெசிலிட்டி, ஹவுஸ் கீப்பிங், சீனியர் ஜிம், ஹை கிளாஸ் வெஜிடேரியன் ஃபுட், சிவா விஷ்ணு ஆலயம், பாடசாலை, கோசாலை, வாக்கிங் ட்ராக், பார்க், travel arrangements, 24 hours security, 24 hours power backup generator, indoor games, entertainment programs. இப்படி பெரியவாளுக்கான சகல வசதிகளோட அமைஞ்சதுதான் ஸ்ரீவத்சம் ஃபேஸ் 2 கௌஸ்துபம் ரிட்டையர்மெண்ட் கம்யூனிட்டி. திருவிடைமருதூர் ஸ்ரீ மகாலிங்க சுவாமி திருக்கோவில் இருந்து 800 மீட்டர்ல அமைஞ்சதுதான் நம்ம கௌஸ்துபம் ட்ரெடிஷனல் ரிட்டையர்மெண்ட் கம்யூனிட்டி. सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिम् विश्वतो वृत्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदगुम् सर्वम् यद्भूतं यच्च भव्यम् उदामृतत्वस्येषानः यदन्नेनातिरोहति एतावानस्य महिमा अथोऽध्यायागश्च पूरुषः पादोऽस्य विश्वभूतानि त्रिपादस्यामृतम् दिवि त्रिपादोर्ध्व उदैत्पुरुषः पादोऽस्येह भवात् पुनः ततो विश्वम् व्यक्रामत् शासनानसने अभि तस्मात् विराडजायत विराजो अधिपूरुषः स जातो अत्यरिष्यत पश्चाद्भूमिमतो पुरः यत्पुरुषेण हविषा देवायज्ञमतन्वत वसन्तो अस्यासीराज्यम् ग्रीष्मजिह्मः शरद्धविः सप्तास्यासन्परिधयः 37 कृताः देवायज्ञन्तन्वानाः अपध्नन् पुरुषम् पशुम् तयज्ञम् बर्हिषि प्रोक्षन् पुरुषम् जातमग्रतः तेन देवा अयजन्त साध्या ऋषयश्च ये तस्माद्यज्ञात् सर्वहुतः सम्भृतम् वृषदाज्यम् पशोगस्तागश्चक्रे वायव्याने आरण्याङ्ग्राम्याश्च ये तस्माद्यज्ञात् सर्वहुतः ऋचः सामानि जज्ञिरे
छन्दागुंसि जज्ञिरे तस्मात् यजुस्तस्मादजायत तस्मादश्वा अजायन्त ये केचोभयाददः गावो हजज्ञिरे तस्मात् तस्माज्जाता अजावयः यत्पुरुषं व्यदधुः कतिधा व्यकल्पयन् मुखं किमस्य कौ बाहू काहूरूपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुराजन्यः कृतः ऊरू तदस्य यद्वैश्यः पद्भ्यागुं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षोः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षम् शीर्ष्णोद्योः समवर्तत पद्भ्याम् भूमिर्दिशः श्रोत्रात् तथा लोकागुम् अकल्पयन् वेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्णम् तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिवदन् यदास्ते धाता पुरस्ताद्यमुदा जहार शक्रः प्रविद्वान् प्रदिशश्च तस्रः तमेवम् विद्वानमृत इह भवति नायः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकम् महिमानः सचन्ते यत्र पूर्वे साध्याः सन्ति देवाः अद्भ्यः सम्भूतः पृथिव्यैरसाश्च विश्वकर्मणः समवर्धताधि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतम् पुरुषम् महान्तम् आदित्यवर्णम् तमसः परस्तात् तमेवम् विद्वानमृत इह भवति नायः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनाम् पदमिच्छन्ति वेधसः यो देवेभ्य आतपति यो देवानाम् पुरोहितः पूर्वो यो देवेभ्यो जातः नमो रुचाय ब्राह्मये रुचम् ब्राह्मम् जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवम् ब्राह्मणो विद्यात् तस्य देवा अशंवसे रीश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टम् मनिधान अमुम् मनिधान सर्वम् मनिधान सहस्रशीर्षम् देवम् विश्वाक्षम् विश्वशम्भुवम् विश्वन्नारायणम् देवमक्षरम् परमम् प्रभुम् विश्वतः परमम् नित्यम् विश्वन्नारायणगुम् हरिम्
विश्वमेवेदम् पुरुषस्तद्विश्वमुपजीवति पतिम् विश्वस्यात्मेश्वरगुम् शाश्वतगम् शिवमच्युतम् नारायणम् महाज्ञेयम् विश्वात्मानम् परायणम् नारायण परम् ब्रह्म तत्त्वन्नारायणः परः नारायण परो ज्योतिरात्मा नारायणः परः यच्च किञ्चिज्जगत्यस्मिन् दृश्यते श्रूयतेऽपि वा अन्तर्बहिश्च तत्सर्वम् व्याप्य नारायणस्थितः अनन्तमव्ययम् कविगुम् समुद्रेऽन्तम् विश्वशम्भुवम् पद्मकोशप्रतीकाशगुम् हृदयम् चाप्यधोमुखम् अथो निष्यामि तस्यान्तु नाभ्यामुपरि तिष्ठति हृदयम् तद्विजानीयाद्विश्वस्यायतनम् महत् सन्ततगुम् शिलाभिस्तुलम् पत्याकोशसन्निभम् तस्यान्ते सुषिरगुम् सूक्ष्मम् तस्मिन् सर्वम् प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वाक्षिर्विश्वतो मुखः सोऽग्रभुक्विभजन् तिष्ठन्नाहारमजरः कविः सन्तापयति स्वम् देहमापातदलमस्तकम् तस्य मध्ये वह्निशिखा अनीलोर्ध्वा व्यवस्थितः नीलतो यदमध्यस्थ विद्युल्लेखे भभास्वरा नीवारशूकवद्वन्वी पीताभा स्यात्तनूपमा तस्याः शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्मा स शिवः सेन्द्रः सोऽक्षरः परमस्वराट् हृदगम् सत्यम् परम् ब्रह्म पुरुषम् कृष्णपिङ्गलम् ऊर्ध्वरेतम् विरूपाक्षम् विश्वरूपाय वै नमः ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् विष्णोर्नुकम् वीर्याणि प्रवोचय्यः पार्थिवानि विममे रजागुंसियो स्कभायदुत्तरगुम् सधस्थम् विचक्रमाणस्त्रेधारुगायो विष्णोरराटमसि विष्णो पृष्ठमसि विष्णोऽस्य प्रेष्ठो विष्णोऽस्योरसि विष्णो ध्रुवमसि वैष्णवमसि विष्णवे त्वा तदस्य प्रियमभिपातो अस्याम् नरो यत्र देवयभो वदन्ति उरुक्रमस्य सखि बन्धुरित्था विष्णोः पदे परमे मध्वमुत्सः प्रदद्विष्णुस्तवते वीर्याय मृगानभीमः कुचरो गिरिष्ठाः यस्योरिषु त्रिषु विक्रमणेषु अधिक्षिजन्ति भुवनानि विश्वा परोमात्रया तनुवावृधाना न ते महित्वमन्वश्नुवन्ति उभेते विद्मरजसि पृथिव्या विष्णोदेवत्वम् परमस्य वित्से विचक्रमे पृथिवीमेघयेताम्
क्षेत्राय विष्णुर्मनुषदशस्यन् ध्रुवदो अस्य कीरयोजनासः पुरक्षितिगुं सुजनिमाचकार त्रिर्देवः पृथिवीमेधयेता विचक्रमे सतच्च सम्महित्वा प्रविष्णुरस्तु तपसस्तवीजान् त्वेषज्ञस्य स्थविरस्य नाम अथो देवा अवन्तु नो यतो विष्णुर्विचक्रमे पृथिव्याः सप्तधामभिः इदं विष्णुर्विचक्रमे त्रेधानि दधे पदम् सबोढमस्य पागुं सुरे त्रीणि पदा विचक्रमे विष्णुर्गोपादाभ्यः ततो धर्माणि धारयन् विष्णोः कर्माणि पश्यत यतो व्रतानि पश्पशे इन्द्रस्य युज्यः सखा तद्विष्णोः परमम् पदगुं सदा पश्यन्ति सूरयः दिवेव चक्षुराततम् तद्विप्रासो विपन्यवो जागृवागुं सत्स्वमिन्धते विष्णोर्यत्परमम् पदम् हिरण्यवर्णाम् हरिणीम् तु वर्णरजतस्रजाम् चन्द्राम् हिरण्मयीम् लक्ष्मीम् जातवेदो महावः ताम् महावः जातवेदो लक्ष्मीमनपगामिनी यस्याम् हिरण्यम् विन्दजङ्गामश्वम् पुरुषानहम् अश्वपूर्वाम् रथमध्याम् हस्तिनाथ प्रबोधिनीम् श्रियम् देवीमुपह्वये श्रीर्मा देवीर्जुषताम् कांसोऽस्मिताम् हिरण्यप्राकारामार्द्राम् ज्वलन्तीम् तृप्ताम् तर्पयन्तीम् पद्मे स्थिताम् पद्मवर्णाम् तामिगोपक्वये श्रियम् चन्द्राम् प्रभाताम् यशसा ज्वलन्तीम् श्रियम् लोके देवजुष्टामुदाराम् ताम् पद्मनेमीम् शरणमहम् प्रपद्ये अलक्ष्मीर्मे नश्यताम् त्वाम् वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाश्च बाह्या लक्ष्मीः उपैतु माम् देवसखः कीर्तिश्च मनिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिम् दधातु मे क्षुत्पिपातामलाम् ज्येष्ठामलक्ष्मी नाशयाम्यहम् अभूतिमसमृद्धिम् च सर्वा निर्नुत मे गृहात् गन्धद्वाराम् दुराधर्षाम् नित्यपुष्टाम् करीषिणीम् ईश्वरीगुम् सर्वभूतानाम् तामिगोपक्वये श्रियम् मनसः काममाकोतिम् वाचः सत्यमशीमहि पशूनाम् रूपमन्नस्य मयश्री श्रयताम् यशः कर्दमेन प्रजा भूता मयि सम्भव कर्दमा श्रियम् वासय मे कुले मातरम् पद्ममालिनी आपसृजन्तस्निग्धानि चिक्लीतपस मे गृहे ऋच देवीम् मातरम् श्रियम् वासय मे कुले
आर्द्रां यः करणीं यष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां पुष्करणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीम् अनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्याश्वान् विन्देयं पुरुषानः पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं महिसन्निधत्स्व श्रियै जातश्रिय अनिर्याय श्रियं वयोजनदृभ्यो दधातु श्रियं वसाना अमृतत्वमायन् भजन्ति सद्यः समिधामितद्योन् श्रिय एवैनन्दच्छ्रियामा दधाति सन्ततमृषावषत्कृत्यं सन्धत्तं सन्धीयते प्रजया पशुभिः य एवं वेद ॐ महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् ॐ महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात् भूमिर्भूम्नाद्योर्वरिणान्तरिक्षं महित्वा उपस्थेते देव्यदितेऽग्निमन्नादमन्ना ध्यायादधे आयङ्गोः कृष्णिरक्रमे दशरं मातरं पुनः पितरं च प्रयं सुवः त्रिगुंशद्धामविराजति वात्पतङ्गायति श्रिये प्रत्यस्य वहद्युभिः अस्य प्राणादपानत्यन्तश्चरति रोचना व्यख्यन्महिषः सुवः यद्वा क्रुद्धः परोवपमन्युना यदवर्त्या सुकल्पमग्ने तत्तव पुनस्तोद्दीपयामसि यत्ते मन्युपराप्तस्य पृथिवीमनुदध्वशे आदित्या विश्वे तद्देवावसवश्च समाभरन् मेदिनी देवी वसुन्धरा स्यात् वसुधा देवी वासवी ब्रह्मवर्चसः पितॄणां श्रोत्रं चक्षुर्मनः देवी हिरण्यगर्भिणी देवी प्रसोदरी प्रसने सत्यायने सीता समुद्रवती सावित्री हना देवी मह्यगी महोधरणी महोव्यतिष्ठा शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषिणी इन्द्रपत्नी व्यापिनी सुरसरिरिहा वायुमती जलशयनी श्रियं धाराजा सत्यं धोपरिमेदिनी सोपरिधत्तङ्गाया विष्णुपत्नीं महीं देवीं माधवीं माधवप्रियां लक्ष्मीं प्रियसखीं देवीं नमाम्यच्युतवल्लभाम् ॐ धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि
तन्नो धरा प्रचोदयात्। ॐ धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नो धरा प्रचोदयात्। शृण्वन्ति श्रोणाममृतस्य गोपा पुण्यामस्यामुपशृणोमि वाचम्। महीम् देवीम् विष्णुपत्नीमझूर्याम् प्रतीचेमेनागुम् हविषा यजामः। त्रेधा विष्णुरुगायो विचक्रमे महेन्द्रियम् पृथिवीमन्तरिक्षम् तच्छ्रोणैत्यश्रव इच्छमाना। पुण्यग्श्लोकम् यजमानाय कृण्वति। गृणाहि कृतवतीतवितराधिपत्यैः पयस्वतीरन्तिराजानो अस्तु। ध्रुवाधिशाम् विष्णुपत्न्यघोरास्येषानासहसो यामनोता। बृहस्पतिर्मातरिश्रोतवायुः सन्धुवाना वाता अभिनो गृणन्तु। इष्टम्भो दिवो धरुणः पृथिव्या अस्येषानः जगतो विष्णुपत्नी। शं नो मित्रः शं वरुणः शं नो भवत्पर्यमा शं न इन्द्रो बृहस्पतिः शं नो विष्णुरुक्रमः। नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षम् ब्रह्मासि त्वामेव प्रत्यक्षम् ब्रह्म वदिष्यामि। ऋतम् वदिष्यामि सत्यम् वदिष्यामि तन्मामवतु तद्वक्तारमवतु। अवतु माम् अवतु वक्तारम्। ॐ शान्तिः शान्तिः शान्तिः। शं नो मित्रः शं वरुणः शं नो भवत्पर्यमा शं न इन्द्रो बृहस्पतिः शं नो विष्णुरुक्रमः। नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षम् ब्रह्मासि त्वामेव प्रत्यक्षम् ब्रह्मावादिशम् ऋतमवादिशम् सत्यमवादिशम् तन्मामावीत् तद्वक्तारमावीत्। आवीन्माम् आवीद्भक्तारम्। ॐ शान्तिः शान्तिः शान्तिः। सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। नमो वाचयाचोदिताय चानुदिता तस्मै वाचे नमो नमो वाचे नमो वाचस्पतये नमः ऋषिभ्यो मन्त्रकृद्भ्यो मन्त्रपतिभ्यो मामृषयो मन्त्रकृतो मन्त्रपतयः पराधुर्माघमृषीन् मन्त्रकृतो मन्त्रपतीन् परादां वैश्वदेवी वाचमुद्यातकम् शिवामदस्ताम् जुष्टान् देवेभ्यः शर्म मेद्यौ शर्म पृथिवी शर्म विश्वमिदम् जगत्
शर्म चन्द्रश्च सूर्यश्च शर्म ब्रह्म प्रजापति भूतं वदिष्ये भुवनं वदिष्ये तेजो वदिष्ये यशो वदिष्ये तपो वदिष्ये ब्रह्म वदिष्ये सत्यं वदिष्ये तस्मा अहमिदमुपस्तरनमुपस्तृणमुपस्तरणं मे प्रजायै पशूनां भूयादुपस्तरणमहं प्रजायै पशूनां भूयातं प्राणापानौ मृत्योर्मापातं प्राणापानौ मामाहादिष्टं मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुवदिष्यामि मधुमतीम् देवेभ्यो वाचमुद्यासकं शुश्रूषेण्यां मनुष्येभ्यस्तन्मा देवा अवन्तु शोभायै पितरोऽनुमदन्तु ॐ शान्ति शान्ति शान्तिः तच्छय्यारावृणीमहे घातुं यज्ञाय घातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् छन्दो अस्तु द्विपदे शं चतुष्पदे ॐ शान्ति शान्ति शान्तिः शं नो वातः पवतां मातरिश्वाशन्नस्तपतु सूर्यः अहनिशं भवन्तु नः सगुं रात्रिः प्रतिधीयताम् समुषानोऽप्यच्छतु समादित्य उदेतु नः शिवा नः शन्तमा भवतु मृडीका सरस्वती माधेव्यामसन्दृशे इडायैवास्त्वशिवास्तु मद्वात्सवन्तो भूयास्ममावास्तोऽस्तिस्मक्यभास्तु सुभूयाद्योऽस्मान् च वयं विष्मः प्रतिष्ठाति प्रतिष्ठावन्तो भूयास्ममा प्रतिष्ठाया चिस्मक्य प्रतिष्ठः सुभूयाद्योऽस्मान् च वयं विष्मः आवातवाहि भेषजं विवातवाहि यद्रपः त्वगं हि विश्वभेषजो देवानां दूत ईयसे द्वामिमौ वातौ वात आसिन्धोरापरावतः दक्षं मे अन्य आवातु परान्यो वातु यद्रपः यदतो वातते गृहे मृतस्य निधिर्हितः ततो नो देहि जीवसे ततो नो देहि भेषजम् ततो नो मह आवह वात आवातु भेषजम् शम्भोर्मयो भोर्नो हृदे प्रण आयोगुं ऋतारिषत् इन्द्रस्य गृहासितं त्वा प्रपद्येत गुह्वाश्वः सहयन्मे अस्ति तेन भूः प्रपद्ये भुवः प्रपद्ये सुवः प्रपद्ये भोर्भुवः सुवः प्रपद्ये वायुं प्रपद्ये नार्तां देवतां प्रपद्ये श्मनमखनं प्रपद्ये प्रजापते ब्रह्मकोशं ब्रह्म प्रपद्य ॐ प्रपद्ये अन्तरिक्षम् पूर्वन्तरम् बृहदग्नयः पर्वताश्च यजावात स्वस्त्या स्वस्तिवान्तया स्वस्त्या स्वस्ति ஸ்ரீவத்சம் ஃபேஸ் 2 ஆன கௌஸ்துபம் ரிட்டையர்மெண்ட் கம்யூனிட்டி நன்னா வரணும்ன்றதுதான். ஸ்ரீவத்சத்துல இப்போ எங்களுக்கு கிடைக்கிற மனசு நிம்மதியும் திருப்தியும் ஸ்ரீவத்சம் ஃபேஸ் 2 கௌஸ்துபத்துல
நிச்சயமா கிடைக்கும். நாங்க இப்போ அனுபவிச்சிருக்கிற பக்தி பரவசத்தையும் கலை நிகழ்ச்சிகளையும் நீங்க நிச்சயம் கௌஸ்துபத்துல அனுபவிக்கலாம்.